आशुशिशानो वृषभो न युग्मो गणागणः क्षोभणश्चर्षणीनां सङ्क्रन्दनो निमिष एकवीरश्शतगुंसेन अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सखद्वंयुधो नर इषुहस्तेन वृष्णा स इषुहस्तैः स निषङ्गिभिर्वशी सग्स्रष्टा स युध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुषर्ध्योर्ध्वदन्वा प्रतिहिताभिरस्ता बृहस्पते परिधेयारतेन रक्षोहामित्रागम् अपवादमानः प्रभञ्जन् सेनाः प्रमृणो युधाजयन्नस्माकमेद्यवितारतानां गोत्रविदं गोविदं वज्रबाकुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगुं सजाता अनुवीरयत्वमिन्द्रगुं सखायो नुसगं रभध्वं बलविज्ञायस्तविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोविते अभिगोत्राणि सहसागाहमानोधायो वीरशतमन्युरिन्द्रः दुष्यवनः पृतनाशाटयुध्योऽस्माकगुंसेन अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्द उग्रं महामनसां भुवनश्चपानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्गर्षयमगवन्नायुधान्युत्सत्वनां नामकानां महागुंसि उद्वृत्रहन्वाजिनां वाजिनान्युद्रतानां जयतामेतु घोषः उपप्रेत जयता नरस्तिरा वस्सन्तु बाहवः इन्द्रो वः शर्म यच्चत्वना दृश्या यथा सत अवसृष्टा परापत शरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषां कञ्चनोच्चिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृते नाभिवस्ताम् पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराविशिका इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु।